यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखम न पराम गतिम्। सर्वेभ्यो नमो नमः। श्रीमद्भगवद्गीतायां भगवान् श्रीकृष्णः वदति यः शास्त्र विधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखम न पराम गतिम्। श्रीमद्भगवद्गीतायाः 16 अध्याये श्लोक संख्या 23। अस्य श्लोकस्य किं तात्पर्यम्? यः शास्त्र विधिमुत्सृज्य यः मानवः यः मनुष्यः शास्त्र विधिं परित्यज्य कार्यं करोति, कार्येषु प्रवृत्तः भवति, शास्त्रीय विधानेन यः कार्यं न करोति, शास्त्रीय रीत्या यः कार्याणि न सम्पादयति, न स सिद्धिमवाप्नोति न सुखम न पराम गतिम्। सः सिद्धिं न प्राप्नोति, तस्य सर्वविधं कार्यं निष्फलं भवति। न सुखं प्राप्नोति न उत्तमां गतिं प्राप्नोति, तस्य सर्वाणि कार्याणि निष्फलानि भजन्ते। ततः अग्रिमे श्लोके भगवान् श्रीकृष्णः पुनः वदति तस्मात् छात्रं प्रमाणं ते कार्याकार्य व्यवस्थितौ। अर्थात शास्त्रेषु प्रतिपादितान् विषयान् प्रमाण रूपेण स्वीकृत्य मनुष्यः मानवः कार्येषु प्रवृत्तः भवेयुः इति। अत्र भगवान् श्रीकृष्णः अर्जुनम् उपदिशति। तर्हि किं नाम शास्त्रम्? शास्त्रम् इत्यस्य शब्दस्य किं तात्पर्यम्? अस्य कः अर्थः? का च व्युत्पत्तिः? शास्त्रेषु अस्य शास्त्रम् इति पदस्य कानि कानि निर्वचनानि वर्तन्ते तद्ज्ञातुं वयम् अग्रे सरामः। अत्र शास्त्रं शास्त्रनिर्वचनं वा शास्त्रशब्दस्य अर्थः कः अग्रे वयं जानीमः। तर्हि आगच्छन्तु। अत्र कश्चन श्लोकः वा किञ्चन लक्षणं शास्त्रस्य श्लोकवार्तिके प्रवृत्तिर्वा निवृत्तिर्वा नित्येन कृतकेन वा पुंसां येनोपदिश्येत तच्छात्रम् अविधीयते। किं प्रवृत्तिर्वा निवृत्तिर्वा कथं? नित्येन कृतकेन वा। नित्येन, नित्येन नाम श्रुतिवाक्येन। श्रुतिवाक्येन, श्रुतिः नाम वेदः। वेदस्य वाक्यानि नित्यानि भवन्ति, शाश्वतिकानि भवन्ति, सार्वकालिकानि भवन्ति। वेदवाक्यानि कदापि अवक्षयानि न भवन्ति। सर्वेषु कालेषु सर्वासु परिस्थितिषु एतानि वाक्यानि नित्यानि। तर्हि तादृशेन श्रुतिवाक्येन वेदवाक्येन वा एवमेव कृतकेन इति शब्दस्य कः अर्थः? स्मृतिवाक्येन। स्मृतिवाक्येन। स्मृतिग्रन्थः, स्मृतिग्रन्थेषु धर्मशास्त्रादिषु यानि वाक्यानि वर्तन्ते तानि स्मृतिवाक्यानि। अतः स्मृतिवाक्येन स्मृतिशास्त्रेषु
प्रदर्शितेन वाक्येन किं कर्तव्यं भवति? प्रवृत्तिः वा निवृत्तिः वा, प्रवृत्तिः वा निवृत्तिः वा, केषु केषु कार्येषु जनाः प्रवृत्ताः भवेयुः, केभ्यः कार्येभ्यः जनाः निवृत्ताः भवेयुः। अर्थात कानि कानि कार्याणि जनैः कर्तव्यानि, किं कर्तव्यं किं च अकर्तव्यं, कश्च धर्मः कः अधर्मः, एवमेव केभ्यः कार्येभ्यः जनाः निवृत्ताः भवेयुः। एवं प्रकारेण एतादृशानि तत्त्वानि यत्र वर्ण्यन्ते तद्भवति शास्त्रम्। अत्र किमस्ति? पुंसां येनोपदिश्यत, पुंसां येनोपदिश्यत, पुंसां मानवानां कृते सन्मार्गं प्रदर्शयति। किं कर्तव्यं किम् अकर्तव्यं, किं नैतिकं किम् अनैतिकं, केषु केषु कार्येषु जनाः प्रवृत्ताः भवेयुः, केभ्यः कार्येभ्यः जनाः निवृत्ताः भवेयुः। एवं प्रकारेण एतादृशः उपदेशः यत्र प्रदत्तः वर्तते, प्रदर्शितः वर्तते, तद्भवति शास्त्रम्। अवगतम्? ओके, साधु। पुनश्च अत्र उक्तमस्ति श्रुति स्मृति सदाचार विहितं कर्म केवलम्। अमुं श्लोकं पद्मपुराणमपि समर्थयति। किं वदति पद्मपुराणं? श्रुति स्मृति सदाचार विहितं कर्म केवलम्, श्रुत्याधारितम् एवमेव स्मृति ग्रंथेषु प्रतिपादितं मार्गम् अनुसृत्य जनाः कार्येषु प्रवृत्ताः भवेयुः इति। ओके, अग्रे सरामः। साधु। तर्हि पुनः अत्र वयं जानीमः शास्त्र निर्वचनं। शास्त्रम् इति पदं कथं निष्पद्यते? शास्त्रम् इति पदमेतत् कथं निष्पद्यते? शास् धातुः, शास् अनुशिष्टौ, अनुशासनम् इत्यस्मिन् अर्थे करणे स्ट्रन् प्रत्ययः अत्र भवति। शास् अनुशिष्टौ करणे स्ट्रन् प्रत्यये सति शास्त्रम् इति पदस्य निष्पत्तिः जायते। पुनः शिष्यते अनेन इति शास्त्रम्। शिष्यते यद्द्वारा येन माध्यमेन मानवाः अनुशासिताः भवन्ति तत् भवति शास्त्रम्। क्लियर? एवमेव शास्ति त्रायते च सर्वमपि लोकं तत् शास्त्रम्। शास्ति शासनं करोति, नियंत्रयति, नियंत्रणं करोति। अद्य अस्माकं समक्षम्, अस्माकं कृते अस्माकं शास्त्राणि वर्तन्ते, तस्मादेव कारणात् वयम् अनुशासितः, तस्मादेव कारणात् समग्र समाजः अनुशासितः, नियंत्रितः, सुव्यवस्थितः वर्तते। शास्त्रं नास्ति चेत् अनुशासनं नास्ति। जनाः अननुशासिताः सन्तः इतस्ततः विचरन्तः कार्याणि सम्पादयिष्यन्ति। अनेन अराजकता, भ्रष्टाचारः एवं प्रकारेण समाजस्य स्थितिः भविष्यति, येन सामाजिकाः तस्मिन् समाजे जीवितुम् उषितुम् अपि न शक्नुयुः। तर्हि शास्त्रं किं करोति? शास्ति अनुशासनं करोति, नियंत्रणं करोति। पुनः त्रायते, अस्माकं रक्षां करोति, सामाजिकानां रक्षां करोति।
सामाजिकान् रक्षयति कथं किं कर्तव्यं किं न कर्तव्यं किं करणीयं किं न करणीयं कः धर्मः कः अधर्मः। एवं प्रकारेण यदा सामाजिकानां ज्ञानं न भवति, जनाः सामाजिकः कुपथगामिनः भवन्ति, तस्मिन् समये तस्मिन् सन्दर्भे एतत् शास्त्रं किं करोति? त्रायते, रक्षां करोति सर्वमपि लोकं समग्रं समाजम्। अवगतम्? ओके। एवं अमरकोशः वदति, अमरकोशे शास्त्रम् इति पदस्य अनेकानि समानार्थकपदानि उल्लिखितानि सन्ति। निर्देशः, निदेशः, शासनं, सृष्टि, आज्ञा इति एवं प्रकारेण शास्त्रम् इति पदस्य अनेकानि पदानि अमरकोशे उल्लिखितानि वर्तन्ते। किंच शास्त्रं नाम निर्देशः ग्रन्थः इत्यमरः। पुनश्च अमरकोशः वदति शास्त्रं नाम किं? निर्देशः। शास्त्रं नाम ग्रन्थः। स च ग्रन्थः 18 विधः। कति विधः सः ग्रन्थः? 18। 18 विधः सः ग्रन्थः। तर्हि अग्रे सरामः। पुनः अत्र शास्त्रम् इत्यस्मिन् सन्दर्भे अस्माकं वाचस्पत्यं कोशग्रन्थः वर्तते। अयं ग्रन्थः वदति, किं वदति? विद्याशब्दस्य प्रयोगः शास्त्रम् इति कृतं वर्तते। शास्त्रम् इति पदस्य पर्यायत्वेन विद्याशब्दस्य तत्र वाचस्पत्यम् इति कोशग्रन्थे व्यवहारः अस्ति। यथा विद्या हेतौ शास्त्रे इति। तर्हि सर्वः विद्याः नाम 18 विद्याः शास्त्रत्वेन परिगण्यन्ते। अस्माकं भारतीय संस्कृतौ भारतीय ज्ञान परंपरायां भवन्तः प्रायः जानीयुः 18 संख्याकाः विद्याः वर्तन्ते। काः ताः 18 विद्याः? भवन्तः वक्तुं शक्नुवन्ति वा? वदेत् कश्चन? अहं वदामि। अस्तु, तर्हि 18 विद्याः अस्मिन् विषये अग्रे विस्तृतरूपेण ज्ञास्यामः। अद्य केवलं सामान्यपरिचयः। अस्माकं शास्त्रं वदति 18 विद्याः। अंगानि वेदाश्चत्वारो मीमांसा न्यायविस्तरः धर्मशास्त्रं पुराणं च विद्या ह्येताश्चतुर्दश। आयुर्वेदो धनुर्वेदो गान्धर्वश्चेति ते त्रयः। अर्थशास्त्रं चतुर्थं च विद्या ह्यष्टादशैवताः इति 18 विद्याः। चत्वारः वेदाः, वेदानां षड् अंगानि शिक्षा कल्प व्याकरण निरुक्त छन्दः ज्योतिषादीनि। पुनः न्यायः मीमांसा धर्मशास्त्रं पुराणम्। एवमेव चतुर्णां वेदानां चत्वारः उपवेदः। आयुर्वेदः धनुर्वेदः गन्धर्ववेदः अर्थवेदश्च। अर्थवेदः अर्थशास्त्रं शिल्पवेदः स्थापत्यवेदः इति नामानि वर्तन्ते। क्लियर? तर्हि 18 विद्याः अपि शास्त्ररूपेण परिगण्यन्ते। शास्त्रेषु 18 विद्यानां ग्रहणं भवति। एवमेव अत्र वयं पश्यामः किं नाम शास्त्रमित्युक्ते पुरुषार्थचतुष्टय प्राप्तिः येन सम्भवति तत् भवति शास्त्रम्।
भारतीय दर्शनानां भारतीय शिक्षा व्यवस्थायाः मुख्यम उद्देश्यं किं? शिक्षायाः मुख्यम उद्देश्यं धर्मार्थकाममोक्षाणां प्राप्तिः पुरुषार्थचतुष्टयम् धर्मः अर्थः कामः मोक्षश्च। तर्हि पुरुषार्थचतुष्टयस्य प्राप्तिः येन संभवति तत्शास्त्रम्। तर्हि पुरुषार्थचतुष्टयस्य प्राप्तिः कथं संभवति इति प्रश्नः जायते यदा वेद ब्राह्मण आरण्यक उपनिषद दर्शन पुराण इतिहासादीनि शास्त्राणि पुरुषार्थचतुष्टयस्य प्राप्तये सहायकानि भवन्ति। एतेषां सर्वेषां शास्त्राणां पठनादनन्तरं पुरुषार्थचतुष्टयस्य प्राप्तिः संभवति। भारतीय दर्शनानि जानन्ति मोक्ष प्राप्तिः धनात् धर्मः ततः सुखम् एवं प्रकारेण नैकाः सुक्तयः वर्तन्ते। तर्हि एतत् भवति शास्त्रं येन पुरुषार्थचतुष्टयस्य प्राप्तिः जायते। एवमेव यया विद्यया सामाजिकावश्यकतानां परिपूर्तिः जायते सा विद्या भवति शास्त्रम्। आधुनिक समाजे आधुनिक युगे जनानां नैकाः आवश्यकताः वर्तन्ते। तासां सर्वासाम् आवश्यकतानां परिपूर्तये यः विद्याः उपकारकाः भवन्ति ताः सर्वाः विद्याः शास्त्ररूपेण ज्ञायन्ते। शास्त्रं नाम केवलं वेदः वेदांग उपनिषद दर्शनं पुराणम् इतिहासः इत्यादिकं न। प्रायः जनानां मनसि चिन्तनं भवति शास्त्रं नाम वेदः, शास्त्रं नाम धर्मशास्त्रं, शास्त्रं नाम पुराणम्। एवं न। यः विद्याः अस्माकं मानवानां सामाजिकानां उपकारं साधयन्ति आवश्यकतानां परिपूर्तिः याभिः विद्याभिः जायते ताः सर्वाः विद्याः शास्त्ररूपेण प्रसिद्धाः भवन्ति। आधुनिक शिक्षा व्यवस्थायां विविधेषु विश्वविद्यालयेषु शिक्षा संस्थासु ये विषयाः संचालिताः वर्तन्ते तत्तद् विश्वविद्यालयेषु पाठ्यक्रमे ये विषयाः वर्तन्ते सर्वेपि विषयाः शास्त्ररूपेण ज्ञायन्ते। आधुनिक शास्त्राणि कला शिल्पं वाणिज्यं विज्ञानं कृषिः अभियान्त्रिकं प्रविधिः टेक्नोलॉजी इति एवं प्रकारेण एतानि सर्वाणि शास्त्राणि वर्तन्ते। अवगतं? तर्हि किं नाम शास्त्रम् इत्युक्ते एवं प्रकारेण अस्माकं शास्त्रेषु निर्वचनं वर्तते। क्लियर? तर्हि वयं पुनः अग्रिमकक्षायां शास्त्रम् इति पदम् अधिकृत्य अन्यान् विषयान् जानीमः। विशेषरीत्या भारतीय शास्त्राणि कानि कानि शास्त्राणि वर्तन्ते, भारतीय शास्त्राणां स्वरूपं, तेषां शास्त्राणां प्रयोजनं किं वर्तते इति एवं प्रकारेण बहवः विषयाः अस्माकं समक्षं वर्तन्ते। अग्रिमकक्षायां वयं पुनः एतेषु सन्दर्भेषु जानीमः। अद्य तावत् अत्रैव वयं भवामः। सर्वेभ्यः धन्यवादः। नमो नमः। पुनर्मिलामः।